नमः सर्वेभ्यः। नमो नमः। रामो राजमणिः सदा विजयते, रामं रमेशं भजे, रामेणाभिहिता निशाचर चमूः, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहं, रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं, देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। दिलीप महोदय। ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकः पाण्डवाश्चैव किमकुर्वत संजय। महोदय, मामकाः पाण्डवाश्चैव। मामकाः पाण्डवाश्चैव किमकुर्वत संजय। तमम्। शाश्वत। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। भगिनी। अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। युयुधानो विराटश्च द्रुपदश्च महारथः। Bhagini, the tha has to be stressed. Maharatha. Ramadevi Bhagini. Ramadevi Bhagini. धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च दैव्यश्च नरपुङ्गवः। उत्तमम्। मुक्ति। युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। सर्व एव again. सर्व एव महारथाः. And the tha has to be stressed. Maharathaha. महारथाः. Samyak. Radha Bhagini. आम् अस्माकं तु विशिष्टाये
तानि बोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थान् ब्रवीमि ते संज्ञार्थम संज्ञार्थं भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च सुजाता देशमुख भगिनी आम् अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः उत्तमं मालती भगिनी अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् नीलम पटोले भगिनी Bhagini, we are not able to hear you. When you call the names, you are not Bhagini? able to hear. Yes, your voice is very low. उमा शंकरन भगिनी अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि उत्तमं रमादेवी भगिनी तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योचैः शङ्खं दध्मौ प्रतापवान् उत्तमं उज्ज्वला भगिनी उज्ज्वला भगिनी ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् उत्तमं राजीवरन् भगिनी ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ पृदध्मतुः उत्तमं प्रमोद महोदय प्रमोद महोदय पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्माव्रकोदरः महोदय हृषीकेशः ऋषिकेशः and वृकोदरः व्रकोदरः व्रकोदरः वृकोदरः व्रिकोदरः आम् व्रिकोदरः सम्यक् Shall I repeat? आम् पाञ्चजन्यं ऋषिकेशः देवदत्त it is हृषीकेशः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं
भीमकर्म वृकोदरः सम्यक् हेमलता भगिनी अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ उत्तमं श्लोका काश्यश्च परमेश्वासः शिखण्डी च महारथाः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः महारथः महारथः धृष्टद्युम्नो दृष्टद्युम्नो सम्यक् प्रिया भगिनी द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खं दद्मुः पृथक् पृथक् भगिनी can you recite the shankhan dadmu again शङ्खां दद्मुः पृथक् पृथक् उत्तमं शाश्वत सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् उत्तमं भाग्यलक्ष्मी भगिनी आम् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः धनुरुद्यम्य आम् वीणा शंकर भगिनी हृषीकेशं तथा वाक्यम् इतमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत रथं स्थापय रथं स्थापयमेच्युत मेच्युत आम् उत्तमं नीति गुप्ता भगिनी नमो नमः नमो यावदेतान्निरीक्षेऽहं योद्धुकामनवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे यावदेतान्निरीक्षेऽहम् यावदेतान्निरीक्षेऽहम् योद्धुकामानवस्थितान् योद्धुकामानवस्थितान् सम्यक् मोहना भगिनी जमुना भगिनी आम् योत्स्यमानान् वीक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः धार्तराष्ट्रस्य सम्यक् रमादेवी भगिनी संजय उवाच एवमुक्तो
युक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। उत्तमम्। सुजाता देशमुख भगिनी। आम्। भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति। उत्तमम्। अश्विनी भगिनी। तत्र पश्यस्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखेस्तथा। तत्र पश्यत् स्थितान् पार्थः। तत्र पश्यत् स्थितान् पार्थः। And here भ्रातॄन्। भ्रातॄन्। सम्यक्। प्रथमेश। श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेय सर्वान् बन्धून् नवस्थितान्। कौन्तेयः and सर्वान् बन्धूनवस्थितान्। सर्वान् बन्धूनवस्थितान्। राजीवरन् भगिनी। कृपया परयाविष्टः विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम्। उत्तमम्। राधा भगिनी। सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते। पथुश्च। वेपतुश्च। आम् सम्यक्। अस्तु। गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च। अस्तु। आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा। श्लोक। आचार्याः पितरः पुत्राः आचार्याः पितरः पुत्राः आचार्याः पितरः पुत्राः
पौत्राः तथैव च पितामहाः तथैव च पितामहाः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः मातुलाश्वशुराः पौत्राः मातुलाश्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा श्यालासम्बन्धिनस्तथा श्यालासम्बन्धिनस्तथा तथा तथा सम्यक् मालती भगिनी आचार्याः पितरः पुत्राः आचार्याः पितरः पुत्राः आचार्याः पितरः पुत्राः one more time भगिनी आचार्याः पितरः पुत्राः पितरः पुत्राः पितरः पुत्राः तथैव च पितामहाः तथैव च पितामहाः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः मातुलाश्वशुराः पौत्राः मातुलाश्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा श्यालासम्बन्धिनस्तथा श्यालासम्बन्धिनस्तथा भाग्यलक्ष्मी भगिनी आचार्याः पितरः पुत्राः तथैव च पितामहाः आचार्याः पितरः पुत्राः तथैव च पितामहाः आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा मातुलाश्वशुराः पुत्राः पौत्राः श्वालासम्बन्धिनस्तथा तथा श्वशुरा पौत्राः श्यालासम्बन्धिनस्तथा एक निमिषं नीलम पटोले भगिनी आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा आचार्यः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः शालासम्बन्धितस्तथा शालासम्बन्धिनस्तथा शालासम्बन्धिनस्तथा भगिनी प्लीज स्ट्रेस दिस धी and tha
सम्बन्धिनस्तथा सम्बन्धिनस्तथा And can you recite the first line? सम्बन्धिनस्तथा Can you recite the first line? आचार्य पितरः पुत्राः आचार्याः पितरः पुत्राः आचार्याः पितरः पुत्राः तथैव च पितामहाः अस्तु. I have sent the attendance link. Please mark your attendance. Swarit. आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा. उत्तमम्. राजीवरन् भगिनी. आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा. उत्तमम्. दिलीप महोदय. आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा. उत्तमम्. धन्यवादः. प्रीति भगिनी. एतान्न हन्तुमिच्छामि एतान् हन्तुमिच्छामि एतान् हन्तुमिच्छामि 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 हन्तुमिच्छामि. भगिनी, this too is hraswa. हन्तुमिच्छामि हन्तुमिच्छामि हन्तुमिच्छामि. घ्नतोऽपि घनतोऽपि घनतोऽपि घ्नतोऽपि घनतोऽपि घनतोऽपि. भगिनी, this gha is half only. घ्नतोऽपि घनतोऽपि घनतोऽपि. correct? No भगिनी, घ्नतोऽपि घनतोऽपि घनतोऽपि. Just practice, it will come. घ्नतोऽपि मधुसूदन घनतोऽपि मधुसूदन घनतोऽपि मधुसूदन. भगिनी, this P is hrasva only. घ्नतोऽपि मधुसूदन घनतोऽपि मधुसूदन सूदन मधुसूदन. भगिनी, this su is dirgha. मधुसूदन मधुसूदन मधुसूदन. अपि अपि अपि. त्रैलोक्य त्रैलोक्य त्रैलोक्य.
राज्यस्य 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 हेतोः किं नु हेतोः किं नु हेतोः किं नु महीकृते महीकृते महीकृते। उत्तमं नीलवेणी भगिनी थैंक यू बेटा। एतान्न हन्तुमिच्छामि एतान्न एतान्नगन्तुमिच्छामि time एकान्नगन्तुमिच्छामि एतान्न यतान्नगन्तुमिच्छामि यतान्नगन्तुमिच्छामि घ्नतोऽपि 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 मधुसूदन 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 अभि अभि त्रैलोक्य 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 राज्यस्य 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 हेतोः किं नु हेतो किं नु हेतो किं नु महीकृते महीकृते महीकृते। उत्तमम् भगिनी एतान्न हन्तुमिच्छामि एतान्न हन्तुमिच्छामि एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन घनतोऽपि मधुसूदन घनतोऽपि मधुसूदन घ्नतोऽपि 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 मधुसूदन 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 अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य भगिनी this api p is hrasva only अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते हेतों किन्नु महीकृते हेतों किन्नु महीकृते हेतोः किं नु महीकृते हेतों किन्नु महीकृते हेतोः किन्नु महीकृते
No, Bhagini, it is not hetoho. It is hetoh kim nu mahi krite. हेतो किन्नु मही कृते हेतो किन्नु मही कृते Samyak. Radha Bhagini. Etannahantumichhami gnatopi madhusudana. एतान्नहन्तुमिच्छामि घ्नतोऽपि मधुसूदन एतान्नहन्तुमिच्छामि घ्नतोऽपि मधुसूदन Gnatopi madhusudana. घ्नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन अपित्रैलोक्यराज्यस्य हेतोः किं नु मही कृते. अपि त्रैलोक्यराज्यस्य हेतोः किं नो मही कृते अपि त्रैलोक्यराज्यस्य हेतोः किं नो मही कृते यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते. विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम. अन्यथा शरणं नास्ति त्वमेव शरणं मम. तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन. धन्यवादः सर्वेभ्यः. राम राम.